व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविंशतिरंशुभे प्लायन् माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अणुदित् सवर्णश्चाप्रत्ययः इति सूत्रस्य व्याख्यानं प्रचलति। तत्र एतस्य सूत्रस्य किं प्रयोजनम् इति विषये विचारः प्रचलति स्म। तत्र भाष्यकारः किमर्थं पुनरिदमुच्यते इति प्रश्नं कृतवान्। तस्य अणसवर्णस्य इति स्वरानुनासिक्यकालभेदात् इति वार्तिकं वार्तिकारेण कथितं। यत्स्य व्याख्यानं भाष्यकारेण कृतं स्वरभेदात् अनुनासिक्यभेदात् कालभेदाच्च अण सवर्णान् न गृह्णीयात्। अर्थात यादृशः वर्णः उपदिष्टः वर्तते अणपदेन तस्यैव ग्रहणं भवितुमर्हेत्, अन्यस्य कस्यचित् ग्रहणं न भवितुमर्हेत्। तत्र कस्य पाठः वर्तते अण इत्यत्र? तत्र वर्णसमाम्नाये अकारः इकारः उकारः ऋकारः लृकारः एकारः ओकारः ऐकारः औकारः एते सर्वेपि वर्णाः तत्र उदात्ताः पठिताः अननुनासिकाः पठिताः। तेषु एते पंचवर्णाः अ इ उ ऋ लृ एते एकमात्रिकाः पठिताः, अर्थात ह्रस्वोदात्त अननुनासिकाः आ इ उ ऋ लृ वर्णाः उपदिष्टाः वर्तन्ते। एवमेव दीर्घोदात्ताननुनासिकाः ए ओ ऐ औ इति वर्णाः पठिताः। एवं अननुनासिकाः यवला पठिताः। अन्ये समेऽपि वर्णाः तत्र प्राथमिकाः ये यथा ते भवन्ति तथा ते पठिताः सन्ति। अणपदेन यतो हि परेणकारेण एतस्य ग्रहणं भवति इति कृत्वा ह्रस्वोदात्त अनुनासिकाः आ इ उ ऋ लृ एते वर्णाः, दीर्घोदात्ताननुनासिकाः ए ओ ऐ औ वर्णाः ये पठिताः सन्ति। तो तर्हि अण इति ग्रहणेन यत्र स एव ह्रस्वः अनुदात्तः भवति, अनुनासिका भवति अथवा दीर्घः भवति तस्य ग्रहणं न भवितुमर्हेत्। किन्तु इष्यते सर्वेषां ग्रहणं स्यात्। तर्हि कथं तेषां तथा ग्रहणं भवितुमर्हेत् इति कृत्वा अणदित् सवर्णश्चाप्रत्ययः इति सूत्रं पठितं। तेन अविधीयमानः अण तस्य ये सवर्णाः सन्ति तेषां समेषां ग्रहणं भवति। अर्थात् तस्य यथा तत्र अ इति अष्टादशानां संज्ञा वर्तते, यतो हि तस्य भेदाः अष्टादश भवन्ति, तस्य संज्ञा भवति अकारः। कथं भूतः अकारः? ह्रस्व उदात्त अनुनासिकः अकारः। स एव सर्वान् गृह्णाति इति तात्पर्यं तत्र व्याख्यातं भगवता भाष्यकारेण। एवं अर्थम एतस्य सूत्रस्य प्रयोजनं वर्तते। एतस्य प्रयोजनं आवश्यकमपि अस्ति इति अस्ति प्रयोजनम् एतत् किं तर्हि इति भाष्यकारेण तथा समाहितम्। अग्रे तत्र वार्तिकं वर्तते। तत्र प्रत्याहारग्रहणे सवर्णाग्रहणम् अनुपदेशात् इति वार्तिकं वार्तिकारेण कथितम्। अर्थात ये ये वर्णाः तत् उच्चार्य
पठिताः सन्ति तेषामेव ग्रहणं वर्तते भवितुमर्हेत्। ये च अनुच्चारिताः वर्णाः तेषां ग्रहणं न भवितुमर्हेत् इति तात्पर्यं वदति भाष्यकारः। कथयति च तत्र प्रत्याहारेण सवर्णानां ग्रहणं न प्राप्नोति। किं कारणम्? आकाशवर्णे दीर्घः इति इत्यत्र यथा न भविष्यति। किं कारणम्? अनुपदेशात्। यथा जातीकानां संज्ञा कृता तथा जातीकानां संप्रत्यायिका स्यात्। ह्रस्वानां च कृते ह्रस्वानेव संप्रत्यायिके दीर्घाणां न स्यात्। वर्णसमाम्नाये तत्र ह्रस्वाः एव वर्णाः पठिताः सन्ति। ह्रस्वेषु अपि यथा अस्माभिः पूर्वमुक्तं यत् ह्रस्व उदात्त अनुनासिकाः वर्णाः आयुरेन्द्रि वर्णाः, दीर्घोदात्त अननुनासिकाः एओ ऐ औ वर्णाः पठिताः सन्ति, तेषामेव ग्रहणं स्यात्। तद् दीर्घाकारस्य प्लुताकारस्य ग्रहणं न भवितुमर्हति। दीर्घ ईकारस्य दीर्घ ऊकारस्य प्लुत ईकारस्य प्लुत उकारस्य एवं भूतानां वर्णानां तत्र ग्रहणं न भवितुमर्हेत्। एवं एतस्य विषये भाष्यकारः यद् प्रतिपादयति यत् यदा ह्रस्वाणां प्रतीतिः स्यात् ते प्रतीयमानाः ह्रस्वाः दीर्घानपि तत्र ज्ञानं कार्यसैत्यन्ति अत्र न दोषः एवं रूपेण तत्र विचारितवान्। एतस्मिन् विषये तत्र कैयटः प्रतिपादयति ननु च ह्रस्वाः प्रतीयमानाः दीर्घान् प्रत्यायिष्यन्ति इति विषये। कैयटः कथयति उच्चारणे प्रत्यायकैः भवितव्यम् इति नास्ति। सन्निहितासु प्रत्यायकाः। भाष्यकारस्य तात्पर्यम् इत्थं वर्तते यत् उच्चरितः एव शब्दः प्रत्यायको न भवति, सन्निहितः प्रत्यायको भवति। तेन ह्रस्व प्रतीयमानाः दीर्घान् प्रत्यायिष्यन्ति इति तस्य तात्पर्यम् आगच्छति। तो तच्च सन्निधानं यथा योगम् अस्त्येव एव रूपेण प्रदीपः प्रतिपादयति। एतस्य शोभनं व्याख्यानं भट्टनागेशेन कृतं। सन्निहितानां बुद्धिसन्निहिता अर्थात ये बुद्धौ भवन्ति ये वर्णाः तेषामपि ग्रहणं भवति। किं तात्पर्यम् एतस्य? यतो हि शब्दाः उपस्थिताः सन्तः बोधं जनयन्ति। चेत् उपस्थिताः नाम बुद्धिस्थाः। बुद्धिस्थाः एव शब्दाः बोधं जनयन्ति। उपस्थितिः किं रूपा भवति? स्मृति रूपा भवति, प्रत्यक्ष रूपा च भवति। तेन एवं नास्ति तत्र प्रत्यक्ष रूपा एव उपस्थितिः बोधं जनयति, स्मृति रूपा या उपस्थितिः सा बोधं न जनयति इति तु न। एतस्य विषये नागेशभट्टः कथयति लिपिस्मारित पदैर्बोधानापत्तेः इति। अत्र किंचित एतस्य जनस्य विचारः वर्तते। किम लिपिं दृष्ट्वा शब्दस्य उच्चारणं भवति स्मरणं वा भवति इति तावत् विचारणीयम्। वस्तुतः यद्यपि लिपिं विलोक्य वयं तत् शब्दस्य ज्ञानं कुर्मः, किंतु तत्रापि लिपिं दृष्ट्वा स्मृतः शब्दः तत्र उच्चरितः भवति, तदनन्तरं प्रत्यायकत्वं स्यात्। अन्यथा लिपिं केवलं लिपीनाम् अवलोकनं कृत्वा तत्र शब्दबोधः न भवितुमर्हति। अतएव वयं किं कुर्मः? लिपिं दृष्ट्वा तस्य वाचनं कुर्मः, उच्चारणं कुर्मः। उच्चारणमपि तत्र त्रिविधं भवति। मानसोच्चारणं, तत्र उपांशोच्चारणं, व्यक्तोच्चारणं माने प्रश्रुतिगोचरोच्चारणं। यदा तत्र उच्चैः स्वरेण उच्चारणं भवति तदा उपांशोच्चारणम् अथवा मानसोच्चारणं भवति। तो उच्चारणं तु भवत्येव। मनसा यदा उच्चार्यते तत्रापि
तेषां लिपि ज्ञातानां शब्दानाम् उच्चारणं मनसा क्रियते, तो उच्चारण तो भवति। मानसोच्चारणं यद् वर्तते तत् तत्र मध्यमा नादेन तस्य उच्चारणं भवति, तत्रापि स्फोटः भवति। यतोहि मध्यमा नादादेव स्फोटस्य तत्र ग्रहणं भवति। वैखरिध्वनि तु स्फोटस्तत्र मध्यमानादस्य उत्साहकः वर्तते इति स्फोटप्रकरणे प्रपञ्चितमस्ति। तेन लिपि स्मारित पदानां तत्र उच्चारणं पूर्वं भवति, अनन्तरं बोधः भवति इति क्रमः। यथा तत्र पुष्पाणि दृष्ट्वैव सुगन्धप्रतीतिर्न भवति, अतएव घ्राणेन्द्रिय ग्रहणेनैव प्रतीतिर्जायते। एवमेव तावत् लिपि दृष्ट्वैव तत्र शब्दबोधः न भवति, लिपि दृष्ट्वा तत् स्मारित पदानां यदा उच्चारणं जायते तदैव बोधः भवति इति कृत्वा उच्चारितः एव शब्दः प्रत्यय उच्चरितः एव शब्दः प्रत्ययः भवति, नानुच्चरितः इति अयं नियमः तत्र साधु एव वर्तते सर्वेषां मतेन। अतः लिपिस्मारित पदैर्बोधा नापत्ते इति यत् कथनं वर्तते नागेशभट्टस्य तत् उचितं नास्ति इत्यर्थः इति बोध्यम्। तेन अत्र प्रत्यक्षरूपा एव स्थितिः वर्तते, स्मृतिरूपा न भवितुमर्हति इत्येव ज्ञातव्यं वर्तते। ह्रस्वा प्रतीयमाना दीर्घान् तत्र तेषां संप्रत्ययनं न भवितुमर्हेत्, किन्तु यदा ह्रस्वे वर्णे तादृशी शक्ति स्वीक्रियते तो शक्त्यार्थोपस्थापकत्वं तदा भवितुमर्हति। तेन अणुदित् इति सूत्रं तो तस्य वर्णस्य तस्य ये भेदाः सन्ति तेषु तत्र स शक्तिं स्वीकरोति, तेन अकारेण सर्वेषां ग्रहणं भवति। अतएव अ इत्यष्टादशानां संज्ञा इत्युक्तं वर्तते। अत्र यत् कथनं वर्तते वार्तिककारस्य ह्रस्व संप्रत्यादिते चेत उच्चार्यमाण शब्द संप्रत्यायकत्वात् शब्दस्य आवचनम्, अर्थात यदा ह्रस्वस्य संप्रत्ययः भवति तेन समेषां बोधः स्यात् इति यत् कथनं वर्तते। ह्रस्वप्रत्यादि चेत उच्चार्यमाण शब्द संप्रत्यायकत्वात् शब्दस्य आवचनम्, अर्थात ह्रस्व संप्रत्ययात् इति चेत, अर्थात यदा उच्चरितः शब्दः प्रत्यायकः भवति नानुच्चरितः इति चेदुच्यते तन्ना तत्र तथा न भवितुमर्हति। तत्र ह्रस्व संप्रत्ययनेन दीर्घादीनां संप्रत्ययः स्यात् इति यत् कथनं वर्तते तन्न समीचीनं। कथम उच्चार्यमाणः शब्दः प्रत्यायको भवति न संप्रतीयमानः, तेन केवलं ह्रस्वस्य संप्रत्ययनेन तस्य दीर्घाणां प्रतिपत्तिः न भवितुमर्हति। अतएव तत्र कथनं वर्तते ऋग् इत्युक्ते सम्पाठमात्रं गम्यते। रीति कथनेन केवलं सम्पाठमात्रस्य अर्थस्य ज्ञानं न जायते, न अस्याः अर्थः गम्यते। अत्र कैयटः यद्यपि प्रतिपादयति यत् प्रतीयमानेन शब्देन अन्यस्य अप्रत्यायनम् इत्यर्थः। प्रतीयमाने शब्देन कस्यचित् अन्यस्य प्रत्यायनं न भवति इत्यर्थः। यद्यपि प्रकरणवशात् विशिष्ट सन्निवेशा ऋक् शब्देन ऋक् प्रत्यायते तथापि सा स्वार्थं न प्रत्यायति, केवलं तत्शब्दमेव प्रत्यायति। यद्यपि अत्र नागेशभट्टः पुनरपि तथैव कथयति लिपिरेव चेष्टादिवत् संकेतेनैव बोधकत्वम्, अतएव लिपौ शब्दत्व भ्रमः बालानां यद्वा लिपावनादेः शब्दतादात्म्य ध्यास बोधकत्वम्, लिपौ शब्दत्व बाधज्ञानवतां पणितानपि अंतःकरणादौ
आत्मत्व प्रत्यय भ्रमत्वं जनताम अनादि सिद्धारोपेण व्यवहारात् बोधोपि इति अत्र विचारितवान्। अत्र कश्चन एवं भूतः प्रवादोपि प्रचलति। लिपिना शाब्दबोधः भवति न वा एवं रूपेण तत्र अस्माभिः पूर्वमेव तत्र प्रतिपादितं लिपौ अनादे शब्दतादात्म्याध्यासबोधकत्वम् इति कथनं वर्तते तदपि न। लिपि दृष्ट्वा तादृशः शब्दः स्मर्यते अनन्तरं शब्दस्योच्चारणं तदा बोधः इति क्रमः कश्चन वर्तते। अनुभवेपि तथा दृश्यते। अन्यथा लिपि दृष्ट्वैव तादृशः शब्दोधः तत्र लिपिं दृष्ट्वा उच्चारणं विनैव शब्दबोधापत्तिः स्यात् तथा तु न दृश्यते। एवं अत्रैव चेष्टा विषयेपि तथैव स्थितिः वर्तते। यस्मिन् शब्द विशेषे चेष्टा भवति चेष्टया सः शब्दः स्मर्यते अनन्तरं तस्य सूक्ष्मोच्चारणं व्यक्तोच्चारणं भवति अनन्तरं बोधः इत्येव क्रमः अस्ति तत्रापि। तथैव तत्र अनुभवेपि दृश्यते। अतः अनुभव विरुद्धम् एतत् समाधानम् एतेषाम् आचार्याणां वर्तते इति प्रतीयते। एवं तर्हि वर्णपाठः एव उपदेशः करिष्यते। भाष्यकारः कथयति भवतु न तत्र वर्णपाठः एव उपदेशः करिष्यति। तस्य किं तात्पर्यम्? अर्थात् ऐवुण् इत्यादि यानि सूत्राणि सन्ति तत्र प्रत्याहारे एव अकारादिभिः आकारादीनामपि ग्रहणं करणीयम्। तो तेषामपि अगादिभिः संज्ञाभिर्ग्रहणं भविष्यति। कथं तत्र भविष्यति तथा ग्रहणं? यतोहि अकारादीनां तथा पाठस्तु नास्ति। तदा उच्यते वर्णपाठे एव उपदेशः करिष्यते तथा तेषां दीर्घादीनाम् उपदेशः करिष्यते किन्तु उपदेशः नास्ति तर्हि ग्रहणं कथं स्यात्? तदर्थमेव एतत् सूत्रम् आवश्यकं वर्तते इति तात्पर्यम्। एतस्य समाधानविषयेपि तत्र चिन्त्यते वार्तिककारेण। वर्णपाठ उपदेश इति चेत् अवरकालत्वात् परिभाषायाः अनुपदेशः। वर्णपाठक्रम उपदेशः इति चेत् अवरकालत्वात् परिभाषायाः अनुपदेशः। अवरकालत्वं कस्य पूर्वकालत्वं कस्य इति तावत् विचारणीयम्। पूर्वकालत्वं वर्तते प्रत्याहारसूत्राणाम् अर्थात् अयुण् प्रभृतीनां सूत्राणाम्। अवरकालत्वं वर्तते पाणिनिपठिसूत्राणां वृद्धिरादैः प्रभृतीनाम्। एतेषां तत्र अवरकालत्वं वर्तते। निष्पन्न अतएव कैयटः लिखति यति निष्पन्नेषु अंगेषु अनया अन्यत्र अस्य चौ इत्यादौ सवर्णानां ग्रहणं भवति नांगेषु नापि स्वस्मिन् अनिष्पन्नत्वात्। तत्र कश्चन क्रमः वर्तते यस्य क्रमस्य विषये चिन्तनमस्ति। तत्र अग्रे तस्य विचारः भविष्यति। पाठे उपदेश इति चेत् अवरकालत्वात् परिभाषायाः अनुपदेशः एतस्याः परिभाषा अत्र अनुपदेशः स्यात्। परिभाषायाः नाम तत्र एतस्याः परिभाषायाः अणुदिसूत्र इति परिभाषायाः तत्र वर्णपाठक्रमे उपदेशः चेत् अवरकालत्वात् परिभाषायाः अनुपदेशः। परिभाषायाः अर्थ परिभाषा शब्देन संज्ञायाः ग्रहणं। कथं भूता संज्ञायाः? एतादृश्याः संज्ञायाः तत्र अणुदिसूत्रेण इति कृतायाः संज्ञायाः। अत्र परिभाषा इति परिभाषा ग्रहणं नास्ति। यतोहि अणुदिस् इति सूत्रं संज्ञासूत्रं वर्तते परिभाषासूत्रम्। अतएव अत्र परिभाषायाः अनुपदेशः एतस्य संज्ञासूत्रस्य अनुपदेशः। वर्णपाठे उपदेशे चेत् अत्र एतस्य सूत्रस्य आवश्यकता एव न भविष्यति। तेन किं परासूत्रात् क्रियते इत्यतः अवरकालः। किं तत्र अवरकालत्वं कथं वर्तते एतस्मिन् विषये अत्र भाष्यकारस्य कथनं वर्तते। किं परासूत्रात् क्रियते इत्यतो अवरकालः इति प्रश्नवाचकत्वं वर्तते अत्र। यतोहि अस्य चौ प्रभृतीनि यानि सूत्राणि सन्ति तानि एतेभ्यः अयुण् प्रभृतिभ्यः
अनन्तरम् उपदिष्टाः इति कृत्वा तेषाम् अवर्कालत्वं वर्तते वा इति प्रश्नः। किं परासूत्रात् क्रियते, सूत्रात् प्रत्याहारसूत्रात् परा अर्थात् परकालिके अनन्तरं क्रियते इति तेषाम् अवर्कालत्वं, तेषां नाम पाणिनिपठितानां सूत्राणां अवर्कालत्वं सिद्ध्यति। ये च प्रत्याहार यानि च प्रत्याहार सूत्राणि सन्ति तानि अनादित्वात् तेषां तत्र पूर्वत्वम् अस्त्येव, परत्वं तत्र पाणिनिसूत्राणां, तेन तेषां तत्र ग्रहणं कथं स्यात्, यतोहि अत्र एवं पूर्वं यदा उक्तं तथा भाष्यकारेण वर्णपाठक्रमे उपदेशे चेत् अवर्कालत्वात् परिभाषा अनुपदेशः। कारणं वर्तते यत् वर्णोपदेशानन्तरम् अणदिस्सवर्णश्चाप्रत्ययः इति सूत्रं यावत् यानि सूत्राणि सन्ति तेषु तत्तत् प्रत्याहारेण केवलानाम् उपदिष्टानामेव ग्रहणं भवितुमर्हति। ये च वर्णाः अन्ये वर्तन्ते तेषां ग्रहणं न भवति। यथा अणप्रदेन ह्रस्वानामेव अ इ उ रि लृ वर्णानां दीर्घाणामेव ए ओ ऐ औ वर्णानां तत्र ग्रहणं स्यात्। दीर्घाणां आ इ उ रि एतेषां प्लुतानां च प्लुतानामेव एचाम् एतेषां ग्रहणमत्र न भवितुमर्हेत्, तेषां पाठाभावात्। अतएव तत्र कारणं किम् अस्ति, सर्वथा अवर्कालैव इति भाष्यकारः वदति। कथं वर्णानाम् उपदेशस्तावत् उपदेशोत्तरकालः इति संज्ञा, इति संज्ञोत्तरकालः आदिरन्तेन सहेता इति प्रत्याहार, प्रत्याहारोत्तरकालः सवर्णसंज्ञा, सवर्णसंज्ञोत्तरकालः अणुदिस्सवर्णश्चाप्रत्ययः इति। सैषा उपदेशोत्तरकालः अवर्कालः सति वर्णानाम् उत्पत्तो निमित्तत्वाय प्रकल्पयिष्यत इत्येतत् न। तात्पर्यं किमस्ति, अर्थात् वर्णानाम् उपदेशः यदा सञ्जातः तदनन्तरमेव इति संज्ञा भवति हलन्त्यमिति सूत्रेण। यदा इति संज्ञा जायते तदा आदिरन्तेन इति सूत्रस्य वाक्यार्थबोधः, तदा आदिरन्तेन सहित इति सूत्रेण प्रत्याहाराणां ज्ञानं भवति। यदा प्रत्याहाराणां ज्ञानं भवति तदा नाझलु इति निषेधसूत्रस्य वाक्यार्थबोधः भवति। तत्र निषेधकशास्त्रबोधानन्तरमेव निषेध्यशास्त्रस्य बोधः इति क्रमः। तेन नाझलौ इति सूत्रशाब्दबोधानन्तरमेव तुल्यास्य प्रयत्नं सूत्रस्य शाब्दबोधः भवति, तेन सवर्णसंज्ञायाः ज्ञानं भवति। अतएव प्रत्याहारोत्तरकालः सवर्णसंज्ञा इति उक्तं वर्तते। अन्यथा आदिरन्तेन तत्र तुल्यास्य प्रयत्नं सवर्णमिति सूत्रे प्रत्याहाराणाम् अपाठात् प्रत्याहारोत्तरकालः सवर्णसंज्ञा इति कथनं व्यर्थं स्यात् इति ज्ञायते। यत् नाझलौ यत् निषेधसूत्रं वर्तते तस्य निषेधसूत्रबोधानन्तरमेव निषेध्यशास्त्रस्य तुल्यास्य प्रयत्नं शास्त्रस्य बोधस्य सत्त्वात् तथा एवं भूतं कथनम् एतस्य जायते। सवर्णसंज्ञोत्तरकालं तत्र यतोहि सवर्णपदबोधानन्तरमेव अणुदिस्सवर्णश्चाप्रत्ययः इति सूत्रस्य शाब्दबोधः जायते इति कृत्वा अणुदिस्सवर्णश्चाप्रत्ययः इत्यनेन सूत्रेण अ इत्यष्टादशानां संज्ञा, इत्यष्टादशानां संज्ञा, उ इत्यष्टादशानां संज्ञा, ऋकारस्त्रिंशतः संज्ञा, ऋकारस्त्रिंशतः संज्ञा एवं रूपेण ज्ञानं भवति। एचो द्वादशानां संज्ञा इति ज्ञानं भवति। तो सैषा उपदेशोत्तरकाल अवर्कालः सति, तो सैषा उपदेशोत्तरकाल अवर्कालः सति वर्णानाम् उत्पत्तो निमित्तत्वाय प्रकल्पयिष्यते। अतः एतेषु मध्ये तत्र अकारः स्वसवर्णान् दीर्घादीन् न ग्राहयिष्यति इति तात्पर्यम्। अतएव एतेषां ग्रहणं न भवितुमर्हति। तदर्थमेव एतत् सूत्रमपेक्षते। तत्र अवर्कालः ये तत्र कालोपदिष्टानि यानि सूत्राणि सन्ति पाणिनिसूत्राणि, एतेभ्यः सूत्रेभ्यः भिन्नानि यानि सन्ति तेषु एव तथा ग्रहणं भवितुमर्हति। अतः भाष्यकारः कथयति
तस्मात् उपदेशः अर्थात तस्य कार्यस्य सिद्ध्यर्थम तेन ह्रस्वेन अकारेण दीर्घादीनां समेषां ग्रहणं स्यात् तदर्थम एतस्य शास्त्रस्य आवश्यकता वर्तते इत्यर्थः। तस्मात् उपदेशः कर्तव्यः इति ज्ञानं भवति। तेन किं भवति? अकाशवर्णे दीर्घः अस्य चौ इत्यादिषु स्थलेषु अकारेण दीर्घादीनामपि ग्रहणं प्रवर्तते। अतएव तत्र दीर्घोऽपि भवति, दीर्घेऽपि तत्र आदेशः भवति। यथा श्रीधन ईशः अत्र अक इति पदेन श्री घटकस्य दीर्घस्य ईकारस्य अक् पदेन ग्रहणं भवति, अन्यथा कथं ग्रहणं भवितुमर्हति? तो तस्मात् उपदेशः कर्तव्यः तेन प्रत्याहारे एव दीर्घः प्लुतः अपि पठनीयः इत्यर्थः इति कैयटः प्रतिपादयति। अत्र भिन्नः विचारः आगच्छति। किम् अणुदिसूत्रे अण् इति पदस्य ग्रहणं करणीयं न वा इति विचारः आयाति। भाष्यकारः एतस्य यद् विचारं विदधाति तत्र वार्तिककारः वार्तिकं पठति। तत्रानुवृत्ति निर्देशे सवर्णाग्रहणम् अनर्थत्वात्। तत्र अनुवृत्ति निर्देशे सवर्णानां ग्रहणं न प्राप्नोति अस्वचौ यस्येति च। किं कारणम्? अनर्थत्वात्। नहि एते अणः ये अनुवृत्ति निर्देशके तर्हि व्यक्षर समरा उपदिश्यन्ते। अत्र अनुवृत्ति पद शब्दस्य कः अर्थः इतावत् विचारणीयः। ये तु वयं जानीमः अनुवृत्तिर्नाम यस्य कस्यचित् पदस्य तस्य यत्र अनुवृत्ति क्रियते तत्र अर्थे तत्पदनिरूपः शक्तिमत्ता तस्मिन् सूत्रे स्वीक्रियते। यथा तत्र हलन्त्यमिति सूत्रं वर्तते, तत्र उपदेशपदम् इत्पदं नास्ति। तत्र तस्मिन् सूत्रे उपदेशो नास्ति इति सूत्रात् उपदेश इति पदस्य इति पदश्चानुवृत्तिर्विधीयते। तेन उपदेश इति निरूपित शक्तिमत्ता हलन्त्यमिति सूत्रे सिद्ध्यति अनुवृत्ति सामर्थ्यात्। तेन उपदेशे अन्त्यं हलिस्यात् इति अर्थे हलन्ति इति पदस्य शक्ति स्वीक्रियते, तेन तथा ज्ञानं जायते इत्यात्पर्यम्। किन्तु अत्र अनुवृत्ति पदार्थः तस्मात् पदार्थात् भिन्नः वर्तते। तर्हि अत्र अनुवृत्ति शब्दः कस्य ज्ञापकः वर्तते? अत्र उच्यते अत्र अनुवृत्तिर्नाम तत्र तद्रूप वर्णस्य निर्देशः। अनुवृत्तिर्नाम तद् रूपस्य वर्णस्य निर्देशः एव अनुवृत्ति निर्देशः। अतएव तत्र अनुवृत्ति निर्देशे सवर्णानां ग्रहणं न प्राप्नोति अस्य चौ यस्येति च। अस्य चौ इत्यत्र अ इत्यत्र अ इति पदेन अवर्णानां ग्रहणं भवति, किन्तु अनेन अकारेण दीर्घादीनां समेषां ग्रहणं न प्रवर्तेत। किन्तु यस्य अकारस्य अस्य इति पदेन उच्चारणं वर्तते ह्रस्वोदात्तानुनासिकस्य तस्यैव ग्रहणः स्यात्, अन्येषां ग्रहणं न स्यात्। एवं यस्येति च। अत्र अकारस्य इकारस्य अकारस्य लोपः भवति। अत्रापि अकारपदेन केवलं तस्यैव अकारस्य ज्ञानं स्यात्, तस्यैव इकारस्य ज्ञानं स्यात्, अन्यस्य ज्ञानं न भवितुमर्हेत्। किं कारणम्? भाष्यकारः कथयति अनर्थत्वात्। किं कारणम्? अनर्थत्वात्। नहि एते अणः ये अनुवृत्ति निर्देशे, अर्थात येषां तत्र अनुकरणं विधाय अन्यत्रोच्चारणं पाणिनिसूत्रेषु वर्तते तेषां वर्णसमाम्नाय अपाठात् अणत्वेन अच्त्वेन हल्त्वेन वा तेषां तथा ग्रहणं न भवितुमर्हति इति तात्पर्यम्।
कथम न ग्रहणम स्यात् तत्र एव न तत्र पृच्छते कथम न ग्रहणम स्यात् अर्थात अणपदेन केषां ग्रहणं भवति अचपदेन केषां ग्रहणं भवति उच्यते ये अक्षर समाम्नाये उपदिश्यन्ते येषाम् अक्षर समाम्नाये उपदेशावरत् तेषाम् एव ग्रहणं भवति अन्येषां ग्रहणं भवितुमर्हति अतः अत्र अस्य इति पदेन केवलं यस्य अकारस्य उच्चारणमत्र वर्तते तस्यैव ग्रहणं स्यात् अन्येषां ग्रहणं तत्र न स्यात् अपि च अयम् अकारः तत्र उद्देश्य घटकत्वेपि अणपदेन तस्य ग्रहणाभावात् तर्हि दीर्घादीनां संज्ञकः न स्यात् इत्यर्थः एवमेव यस्येति चेत्यत्रापि बोध्यम् तो भवतु नाम न भवेत् ग्रहणं तेन किम् तदेवं तर्हि अनर्थत्वात् अनुवृत्तौ न अनुपदेशाच्च प्रत्याहारेण यदा अणत्व अनर्थत्वं स्यात् तर्हि अनुवृत्तिर्न स्यात् अर्थात् तस्य तादृशरूपेण तत्र गृहनिर्देशः न करणीयः भवेत् उपदेशोऽपि नास्ति तर्हि प्रत्याहारे तस्य ग्रहणं न स्यात् प्रत्याहारे ग्रहणं स्यात् तर्हि सवर्णानां संग्राहकं न स्यात् उच्यते चेदम् अणसवर्णान् गृह्णाति इति वचनात् भविष्यति तो अणसवर्णान् गृह्णाति इति वचनात् भवित्यस्य किं तात्पर्यम् इत्येतस्मिन् विषये तत्र कैयटः कथयति अण् सदृशः अण् इति ग्रहीष्यति इत्यर्थः अण् सदृशः अण् वर्तते एतस्य विषये एव तत्र प्रतिपादितमस्ति यत् आदिरन्तेन सहेता इति सूत्रे आदिशब्दः आदिसदृशस्य लक्षकः अन्त्यशब्दः अन्त्यसदृशस्य लक्षकः भवति तेन अन्त्येन अन्त्यसदृशेन इता आदिः आदिसदृशः अद्यन्ताक्षित समुदाय घटक वर्णानां संज्ञकः भवति इत्येव रूपेण अर्थः स्वीक्रियते तेन यथा अत्र अण् इति शब्दः वर्तते तो अणित् पदेन यद्यपि वर्ण समाम्नायिकानामेव ग्रहणं भवति तत्सदृशः एव अणुदित्यादि सूत्रेषु पठितः अण् तत्सदृशाः एव भवन्ति तत्र अस्य चौ यस्य इति च इत्यादि पठिताः वर्णाः अतएव अत्र प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा इत्यपि स्वीक्रियते तत्र प्रत्याहारवाच्यत्वं यद्यपि वर्णसमन्वय घटकानामेव तद्वाच्यवाच्यत्वं यथा दीर्घादौ वर्तते तथैव तत्सदृशोऽपि वर्तते इति कृत्वा अणत्वेन तेषां ग्रहणं स्यात् इति धिया अत्र प्रतिपादितं वर्तते यत् अणसवर्णान् गृह्णाति इति वचनात् भविष्यति इत्यर्थः अत्र भाष्यकारः प्रतिपादयति वचनाद् यत्र तन्नास्ति अर्थात् नेतं वचनात् लभ्यम् अस्ति हि अन्यत् एतस्य वचने प्रयोजनं किं य एते प्रत्याहारणादितः वर्णाः तैः सवर्णानां ग्रहणं यथा स्यात् अणुदित् सवर्णश्च प्रत्ययः इति वचनस्य प्रयोजनम् एतद् वर्तते यत् य एते प्रत्याहाराणाम् आदितः वर्णाः सन्ति तैः सवर्णानां ग्रहणं स्यात् अर्थात् अत्र अकारेण अकारस्य ये सवर्णाः सन्ति इकारस्य ये सवर्णाः सन्ति उकारस्य ये सवर्णाः सन्ति तेषां ग्रहणं भवति किन्तु तद् भिन्नतया सूत्रेषु पाणिनिसूत्रेषु पठिताः ये सन्ति तेषां ग्रहणं न भवितुमर्हति एवं तत्र कथं
अनर्थत्वं तेषाम् अनुच्चारणं वर्तते। अत्र अनन्तरं समाधानं भाष्यकारः कथयति एवं तर्हि सवर्णे अणग्रहणम् अपरिभाष्यम् अकृतिग्रहणात्। सवर्णे अणग्रहणम् अपरिभाष्यम् अर्थात् सवर्णे अणग्रहणं न भविष्यति इति न वक्तुं शक्यते। अपरिभाष्यं तस्य व्याख्यानं न तथा कर्तुं शक्यते। कथम्? आकृतिग्रहणात्। यतोहि अत्र जातिपक्ष स्वीक्रियते। व्यक्तिपक्षे एव एतादृशी स्थितिः भवति यत् वर्णसमाने पठिता तेषां ग्रहणं स्यात्, यतोहि तेषामेव अणसंज्ञा भवति, असंज्ञा भवति। ये अन्यत्र ये वर्णाः सन्ति तेषां ग्रहणं न स्यात् वर्णसमाने अपठितत्वात्, यतोहि प्रत्युच्चारणे शब्दो भिद्यते इति कृत्वा वर्णसमाने पठिताः वर्णाः भिन्नाः, अन्यत्र पठिताः भिन्नाः। तेषां भिन्नत्वात् तेषाम् अण्त्वेन अस्त्वेन वा हल्त्वेन वा तेषां ग्रहणं न भवितुमर्हेत्। किन्तु अत्र आकृतिग्रहणात् तत्र सर्वं सिद्धं भवति। अवर्णाकृतिः उपदिष्टा सर्वम् अवर्णं कुलं ग्रहीष्यति। अत्र अयोनिघटकः यः अकारः पठितः वर्तते न केवलं स्वस्य ग्राहकः भवति, अपि तु अत्वजात्यवच्छिन्नाः ये सन्ति तेषां समेषां ग्राहकं भवति इत्यर्थः। तो यदा अवर्णाकृतिः उपदिष्टा सर्वम् अवर्णं कुलं ग्रहीष्यति, एवम् इवर्णाकृतिः उपदिष्टा सर्वम् इवर्णकुलं, सर्वम् उवर्णाकृतिः सर्वम् उवर्णाकृतिम्, एवं रूपेण एतेषां तथा ग्रहणं स्वयमेव स्यात्। अत्र अण् इत्यस्य ग्रहणस्य आवश्यकता नास्ति इत्यर्थः। अत्र अपि कश्चन विचारः आगच्छति। ननु च अन्याकृतिः अकारस्य अन्य आकारस्य। भवान् कथयति उपदिष्टा अवर्णाकृतिः सर्वम् अवर्णकुलं ग्रहीष्यति, किन्तु तथा न भवितुमर्हति। अत्र यः अकारः वर्णसमाम्नाये पठितः सः कीदृशः? एकमात्रिकः। तस्य ये सन्ति सवर्णाः ते एकमात्रिकाः एव सवर्णाः स्युः, अन्ये कथं भवितुमर्हन्ति? यतोहि तेषां भिन्नता वर्तते। तत्र एकमात्रिक स्वरूपं वर्तते, तत्र द्विमात्रिकं स्वरूपं वर्तते दीर्घाणां, त्रिमात्रिक स्वरूपं वर्तते प्लुतानां। तर्हि एकमात्रिका उपदिष्टा अवर्णाकृतिः द्विमात्रिकां त्रिमात्रिकाम् अवर्णाकृतिं कथं ग्रहीष्यति इति धिया अत्र विचारः भवति। ननु चास्य अवर्णाकृतिः अकारस्य अन्याकृतिः अकारस्य अन्य आकारस्य। तो श्रुति भेदात् तत्र भेदः प्रतीयते इति कृत्वा कथं तेषां ग्रहणं स्यात्? भाष्यकारः समादधाति अनन्य आकृतिः अकारस्य आकारस्य च, अर्थात् आकाराकृतौ च भेदः नास्ति इत्यर्थः। तत्र कश्चन भेदः नास्ति। कथं भेदः नास्ति इत्यपि तावत्, यतोहि भेदस्तु प्रतीयते एव। अकारः एकमात्रिकः, आकारः द्विमात्रिकः, आकारः त्रिमात्रिकः। तो सत्यपि श्रुति भेदे अनन्याकृतिः अकारस्य आकारस्य इति कथनं तु साहसमात्रमेव प्रतीयते भाष्यकारस्य। तत्र तु कश्चन तर्कः एव नास्ति। तत्र उच्यते तत्र अनेकान्तो ह्यन्यत्वकरः इति वार्तिककारः वार्तिकं पठयति। यो हि अनेकान्तेन भेदः न असौ अन्यत्वं करोति। तात्पर्यं किमस्ति एतस्य? तात्पर्यम् इत्थं वर्तते यत् आकारस्य भेदे सत्यपि
स्वरूपस्य अभेदस्य सत्त्वात्, स्वरूपे अभेदस्य सत्त्वात् तत्र अनन्यत्वं न भवति। कथम्? तत्र यथा अयं गौः, अयं गौः, एकः गौः, अत्र गौ शब्देन वृषभः, तेन पुल्लिङ्गः शब्दः गौ इति भवति। तत्र एकः गौः अतीव दुर्बलः रुग्णश्च वर्तते, एकश्च गौः तत्र हृष्टपुष्टः बलिष्ठः भवति, बलिवर्धः वर्तते। उभयत्रापि गोत्वधर्म एक एव, भिन्नः न भवति। अनन्यत्वं, तत्र अन्यत्वं कुत्र जायते? यथा अयं गौः, अयम् अश्वः। अत्र यतो हि गवि गोत्वधर्मः, अश्वे अश्वत्वधर्मः, तो धर्म भेदः एव अन्यत्वकरः भवति। तत्र एकस्मिन् तत्र एकस्यैव धर्मस्य उभयत्र सत्त्वात् तत्र भेदः न वक्तुं शक्यते। एवं भाष्यकारः प्रतिपादयति, अनेकान्ताः हि अन्यत् अनन्यत्वकरः, यो हि अनेकान्तेन भेदः नासौ अन्यत्वं करोति। अनेकान्तत्वेन भेदः वर्तते, तत्र धर्मे भेदः नास्ति, तत्र आकारे भेदः वर्तते। अतएव कथयति, तद् यथा न हि यो गौश्च गोश्च भेदः सः अन्यत्वं करोति, यस्तु खलु गोश्च अश्वस्य च भेदः सः अन्यत्वं करोति। यतो हि अत्र तत्र भेद बुद्धि तथा भवति। यतो हि अन्योन्याभावः, तादात्म्य संबंधावच्छिन्न प्रतियोगिता का अभाव, अन्योन्याभावः, तत्र तादात्म्यावच्छिन्न प्रतियोगिता का अभाव वर्तते। गौः अश्वो न गोत्वात्, तत्र गवि गोत्वधर्मः, अश्वे अश्वत्वधर्मः, अतः अत्र तादात्म्य संबंधावच्छिन्न प्रतियोगिता का अभाव वर्तते कृत्वा अत्र भेदः वर्तते। गोश्च भेदः नास्ति। कथं? तत्र तादात्म्य संबंध प्रतियोगिता का अभावः एव नास्ति, अतः तत्र भेदः न वक्तुं शक्यते। फलतः यः अकारः स एव आकारः, स एव आकारः, न कश्चन तत्र भेदः। अन्यतोपि तत्र मतान्तरेण दर्शयति, सवर्णे अर्णग्रहणम् अपरिभाष्यम् आकृतिग्रहणात् अनन्यत्वम्। सवर्णे अर्णग्रहणम् अपरिभाष्यम् वर्तते। कथम्? आकृतिग्रहणात् अनन्यत्वं भविष्यति। आकृतिग्रहणात् तत्र अनन्यत्वं भविष्यति। अनन्य आकृतिः आकारस्य आकारस्य च, अर्थात् भिन्नाकृतिः नास्ति। अनन्यानाम् अन्य तत्र अन्याभावः, नान्यः अनन्यः, अर्थात् अभिन्नाकृतिः आकारस्य आकारस्य च। अत्वधर्मः अकारे वर्तते, आकारे वर्तते, आकारेपि वर्तते। अत्र दीर्घ आकारः प्लुतस्यापि उपलक्षकः इति वक्तव्यम्। तेन समेषाम् अनेन बोधः जायते इत्यर्थः। अनेकान्तः अनन्यत्वकरः। एकान्त इति शब्दस्य, अनेकान्त इति शब्दस्य किं तात्पर्यम्? यो हि अनेकान्तेन भेदः न असौ अन्यत्वं करोति। अनेकान्तेन अर्थात् तत्र एकस्मिन् एव विद्यमानः यः धर्मः सर्वत्र वर्तते तत्तेषु सर्वेषु अनेकान्तत्वं जायते इति। अनेकान्तेन यो भेदः स अन्यत्वकरः न भवति इत्यर्थः। यतथा न यो गोश्च भेदः सो अन्यत्वं करोति, यस्य खलु गोश्च अश्वस्य च भेदः सः अन्यत्वं करोति। तदवच्च हल ग्रहणो स्युः एवमेव हल विषये वर्तते। एवं च कृत्वा हल ग्रहणे सिद्धं भवति। कथं? तत्र हल इति पदेनापि यस्य हलः पूर्वमुदेशः तस्य हलः अन्यत्रापदेशः, तयोः अन्यत्वं न भवति। तेन किं भवति? झलो झलि, अवात्ताम् अवात्तम् अवात्त। अत्र झलो झलि इत्यनेन
सिचः लोपः भवति। तो यत्र एतन्नास्ति अणसवर्णान् गृह्णाति। तो अत्र तु तद्वच्च हल ग्रहणेषु अर्थात हल ग्रहण विषयेपि आकृति ग्रहणादेव तेषां तथा ग्रहणं तत्रापि सिद्ध्यति। अत्रापि तत्र व्यक्तिपक्षे तु अत्र अयं विचारः यः वर्तते झलोझलि इति व्यक्तिपक्षः। तेन अवात्ताम् इत्यत्र पूर्वमपि तकारः अन्यत्रापि तकारः, यद्यपि तकारत्वेन एकः एव तकारः, किन्तु व्यक्तिशः तत्र तद्भिन्नत्वं वर्तते। अस्माद्धेतोः अत्र झलोझलि इति सूत्रेण लोपः, अन्यथा तत्र एकस्यैव तत्र सत्तास्य लोपः न भवितुमर्हति इति कृत्वा एवं वर्तते। तो यत्र एतन्नास्ति यथा एवं स्वरूपं यत्र न वर्तते तत्रैव अणसवर्णान् गृह्णाति इत्यर्थः। तो एवं रीत्या अत्र अणग्रहणस्य प्रत्याख्यानं भगवान् भाष्यकारः करोति, अर्थात आकृति ग्रहणेनैव सर्वेषां तत्र अवर्णानाम् अकारेण ग्रहणं भवितुमर्हेत्। तत्र एतस्य अणिति सूत्रस्य आवश्यकता न वर्तते। अनेकान्तो हि अनन्यत्वकरः अनेन सिद्धं भवति। किन्तु अत्रापि एकः पक्षः द्रुत विलम्बितयोश्चानुपदेशात् द्रुत विलम्बितयोश्च अनुपदेशात् मन्यामहे आकृत ग्रहणा सिद्धमिति यदं कस्याश्चित् वृत्तौ वर्णान् उपदिश्य सर्वत्र कृति भवति। यतो हि द्रुत विलम्बितयोः तत्र उपदेशः नास्ति कुत्रापि, केवलं सामान्येन वर्णानां तत्र वृत्तीनां वृत्तिविशिष्टत्वेन वर्णानां उपदेशः नास्ति इत्यर्थः। तेन वृत्तिम् आदाय तत्र वर्णभेदोऽपि न भवति। अतएव कथं तत्र द्रुत विलम्बितयोः अनुपदेशात् मन्यामहे आकृति ग्रहणात् सिद्धम् यदयं कस्याञ्चित् वृत्तौ वर्णान् उपदेश्य सर्वत्र कृति भवति। तत्र द्रुते वृत्तौ द्रुतायां वृत्तौ उच्चार्यते तदापि तत्र विलम्बितायां वृत्तौ अपि तस्य ग्रहणं भवति, मध्यमायां वृत्तौ अपि तस्य ग्रहणं भवति। अतएव यदयं कस्याश्चित् वृत्तौ वर्णान् उपदेश्य सर्वत्र कृति भवति। सर्वत्र कृति भवति नाम सर्वत्र वृत्तिषु तस्य ग्रहणं भवति। वृत्तेः भिन्नत्वेपि वर्ण भिन्नत्वं नैव जायते इत्यर्थः। अत्र प्रश्नः भवति, अस्ति प्रयोजनम् एतत्, अर्थात एतस्य प्रयोजनम् अस्ति वा? भाष्यकारः तत्र कथयति किं तर्हि अर्थात अस्ति इत्यर्थः। अत्र प्रश्नः भवति वृत्ति पृथक्त्वं तु नोपपद्यते, अर्थात वृत्तेस्तु पृथक्त्वं नोपपद्यते। तत्र यथा वर्णानां तत्र भिन्नता वर्तते, एकमात्रिकः वर्णः, द्विमात्रिकः वर्णः, त्रिमात्रिकः वर्णः। एकमात्रिकः ह्रस्वः, द्विमात्रिकः दीर्घः, त्रिमात्रिकः प्लुतः। तो ह्रस्वदीर्घाय प्रमाणरक्षणापि तत्र रक्षणा वृत्तिर्तत्र भेदिका न भवति। इत्थम् उच्यते चेत् तर्हि वृत्तिर्न भेदिका भवति तर्हि खट्वाभि इत्यत्रापि, यद्यपि खट्वाभि अत्र खट्वा इत्यत्र दीर्घाकारः, तन्तु भेदस्य अभावात् अतोभिसैस् इत्यत्र ऐ स्यात्, तेन खट्वैः रूपं स्यात्, खट्वाभीति न स्यात्। कथम् एतस्य समाधानं स्यात्? तत्रोच्यते तस्मात् तत्र तपर निर्देशः सिद्धम् उच्यते, अतएव तत्र तपर निर्देशः क्रियते। अत्रात् यत्र एकमात्रिकः वर्णः भवति अकारः तत्रैभिस् भवति। यतोहि अत्र तपरकरणेन एकमात्रिकत्वं तत्र नियम्यते। तस्मात् तत्र तपर निर्देशः सिद्धम्, तस्मात् तपर निर्देशः कर्तव्यः। उच्यते न कर्तव्यः, क्रियते न्यास एव। अतो भिस् ऐस्, अर्थात अतः परस्य भिसः ऐस् भवति। अत्र न्यासकरणस्य आवश्यकता एव नास्ति। तो एवं रीत्या अत्र व्यक्तिपक्षे आकृतिपक्षे अर्थात जातिपक्षे
अणग्रहणस्य प्रत्याख्यानं भवति अणिदिति सूत्रे। तत्र प्रश्नः भवति किं सामान्येन एतस्य सूत्रस्य अण इत्यस्य प्रत्याख्यानं करणीयं वा न वा करणीयम्? तत्र एवं वर्तते, शास्त्रे पक्षद्वयम्, जातिपक्षोऽपि वर्तते, व्यक्तिपक्षोऽपि वर्तते। अतएव व्यक्तिपक्षमादाय स्वरूपाणाम एक शेष तो स्वरूपाणाम एक शेष तत्र स्वरूपाणाम एक शेष एक विभक्तो इति सूत्रं वर्तते। जातिपक्षमादाय तत्र जात्याख्यायाम् एकस्मिन् बहुवचनमनन्तरस्याम् इति सूत्रं वर्तते। व्यक्तिपक्षमादाय एव स्वरूपाणा तत्र द्वे द्विवचनैकवचने बहुषु बहुवचन इत्यादि वर्तते। तेन उभौ अपि सिद्धान्तौ शास्त्र सिद्धौ वर्तेते। तो येषां मते अत्र जातिपक्षः वर्तते तेषां मते अणुदित सूत्रे अणग्रहणं न करणीयं भवति, किन्तु येषां मते व्यक्तिपक्षः वर्तते तेषां मते अणग्रहणम् आवश्यकं भवति। अथ च दीर्घादीनां ग्रहणमपि तत्र अनेव रीत्या अर्थात तत्र आदिरन्तेन सहित सूत्रे तत्र सादृश्य ग्रहणे तेषां समेषां ग्रहणं भवितुमर्हति। अतः तत्रापि कश्चन दोषः नास्ति। एवं तत्र विचारः भवति एतेषां समेषां विषये। अतः अणुदिति सूत्रे आवश्यकं भवेत्। अतएव कैयटः कथयति तत्र नहीं तत्र एवं तत्र क्रियते तत्र भाष्यकारः एव कथयति तस्मात् तत्र तप निर्देशः कर्तव्यः न कर्तव्यः क्रियते न्यास एव अतोभिः ऐस् इति। कैयटः एतस्य व्याख्यानं कथयति अवश्य कर्तव्यतां दर्शयति। व्यक्तिपक्षे अणसवर्णान् गृह्णातीति प्रसंगः। सूत्र प्रत्याख्याने तु आकृति ग्रहणात् उदित ग्रहणं कर्तव्यमेव। नहि वर्ग्याणाम् एकाकृतिः योगोऽस्ति इति स्थिते कुहोश्चरित्यादौ भाव्यमानस्य उदित्व सामर्थ्यात् अप्रत्याहिति निषेधो नावतरेत्यण अणसु एव अयं निषेधः प्रत्याख्यान पक्षे भाव्यमानेषु यथा श्रुतं रूपम् उत्पद्यते इति आकृति ग्रहणेऽपि भिन्न कालानां ग्रहणं न भवति। तात्पर्यं किम्? आकृति ग्रहण पक्षेऽपि तत्र भिन्न कालानां ग्रहणं न भवितुमर्हति इति कृत्वा तत्रापि अणग्रहणस्य आवश्यकता वर्वर्त्येव। यथा पशुना यजेत् पशुम् आलभेत् इति उत्पत्तिवाक्यात् संख्या विवक्षते तथैव तत्र ह्रस्व दीर्घादीनां विषये तत्र प्रसंगः स्यादेव। यद्यपि उदात्तादीनां ग्रहण विषये तत्र दोषः न भवितुमर्हति। कथं? गुणाः अभेदकाः इति कृत्वा तथा तेषां ग्रहणं भवितुमर्हेत्, किन्तु तत्र कालविषये तत्र गणना करणीया एव। अतएव अनुवादे नान्तरीयकत्वात् एक व्यक्त्युच्चारणेऽपि सकल व्यक्तिग्रहणम् इति उक्तं वर्तते। एवं यथा ग्रहं सम्राष्ट्रित सर्वेषां ग्रहाणां तत्र प्राजापत्यानां ग्रहाः इत्यादिभ्यः वाक्येभ्यः ज्ञातानां सम्मार्जनं भवति। फलतः जातिपक्षोपूचितः वर्तते, व्यक्तिपक्षोपूचितः वर्तते। अतः यादृशाः तत्र प्रयोगाः सन्ति तद्रीत्या तत्र जातिपक्षः व्यक्तिपक्षः उभयोः ग्रहणं कर्तुं शक्यते। एवं रीत्या एतस्य सूत्रस्य तत्र सम्यक् व्याख्यानं सञ्जातम्। अत्रापि एकः शोभनः पक्षः विचारितः अभवत् यत् उच्चरितः एव शब्दः प्रत्यायको भवति नानुच्चरितः इति विषये यद्यपि अन्ये समेऽपि व्याख्याकाराः उच्चरितः एव शब्दः प्रत्यायको भवति इत्येवं स्वीकुर्वन्ति,
न हि मोदक स्मरणेन तत्र मधुरत्वं गम्यते अपितु मोदक भक्षणेन मधुरत्व प्रतीतिः जायते एव उच्चरितः न खलु पुष्पस्मरणेन गन्धप्रतीतिः जायते पुष्पस्य आघ्राणेनैव गन्धप्रतीतिः जायते तथैव वर्णानाम् उच्चारणे एव तत्र शब्दबोधः भवितुमर्हति स्मरणेन तत्र शब्दबोधः न भवितुमर्हति किन्तु अत्र नागेशभट्टः अथ च प्रदीपकारः एतस्मिन् विषये यथा पूर्वम् अस्माभिः उक्तम् आसीत् यत् उपस्थितिविषये तेषां तत्र स्थितिः भिन्नः विशेषरूपेण तत्र उद्योतकारस्य सः कथयति सन्निहितानां बुद्धिसन्निहिता शब्दाः उपस्थिताः बोधं जनयन्ति उपस्थित तत्र द्विविधा स्मृतिरूपा प्रत्यक्षरूपा च तत्र प्रत्यक्षरूपा एव शोभना इति न वक्तुं शक्यते अपि स्मृतिरूपापि तत्र ग्रहीतुं शक्यते अतएव लिपिस्मारित पदैः अपि वो शब्दबोधः दृश्यते अन्यथा बोधानापत्तिः स्यात् किन्तु तत्र कथं शब्दबोधः भवति इति विषये अनेन जनेन प्रतिपादितं तेन उच्चरितः शब्दः प्रत्यायकः भवति नानुच्चरितः इति सिद्धान्तः सम्यक् सिद्ध्यति इत्येव विनिवेद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।